अस्तु मान्यः मङ्गलं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघावुना सेव्यतामक्षयो धीरासश्रिये चामृताय च। गतपाठे वयम् अग्न्यादिकोणस्य नामद्वयम् क्लीबाब्जयम् त्वपदिशं दिशोर्मध्ये विदिक् स्त्रियाम् तन्नामद्वयम् अपदिशं विदिक् इति पठितवन्तः। ततः मध्यमात्रस्य नामद्वयम् तत्र अभ्यन्तरं त्वन्तरालम् इति एतेन वचनेन पठितवन्तः। ततः मण्डलाकारेण परिणतसमूहस्य नामद्वयं पठितवन्तः। चक्रवालं तु मण्डलम् इति। इदानीं तावत् पञ्चदशनामानि मेघस्य पठनीयानि सन्ति। तत्र अभ्रं मेघो वारिवाहः स्तनयत्नुर्बलाहकः धाराधरो जलधरः तडित्वान् वारिदोङ्बुभृत् इति। एतत् अद्य पठामः। ततः घनजीमूतमोदिरजलमुग्धूमयोनयः इत्यपि नामानि सन्ति। तानि अपि यथाक्रमम् अग्रे पठिष्यामि। तर्हि अभ्रम् नपुंसकलिङ्गे भवति। आम्, व्याख्याता द्विधा अत्र वित्तिं कथयति, पश्यन्तु। क्षणमेकम्। अपो बिभर्ति। अप अर्थात जलम, तस्य द्वितीया अपशब्दस्य द्वितीया विभक्ते बहुवचने अपो बिभर्ति भ्रियभरणे। ततः मूलविभुजादित्वात् कः वार्तिकमेतदस्ति। क प्रत्ययः भवति। अप भृ क क इत्यस्य अ अवशिष्यते। भृ स्थाने रेफादेशः। ततः अप भृ अ अप भ्र पकारस्य जष्ट्वेन बकारः आयाति। अभ्र। अत्र पश्यन्तु। के अभ्रं बकारवदिति वैयाकरणाः इति मुक्ताचार्यः एवं कथयति। नाम अप इति शब्दस्य पकारः बकाररूपेण अत्र दृश्यते अभ्रम्। परन्तु मूले तु तथा नास्ति। तथा नास्ति चेत् व्युत्पत्तिः प्रदर्शिता अस्ति एव। अतः प्रकारान्तरेण अपि व्युत्पत्तिं कथयति। अभ्रगतौ अभ्रति नाम गच्छति, गमनं करोति। अभ्रशब्दात् नन्दीग्रहीपचादिभिः अभ्रधातोः नन्दीग्रहीपचादिभिः चः इत्यनेन अच् प्रत्ययः भवति। अभ्र अ। ततः यस्य चैतन्येन अलोपे अभ्र विभक्तिकार्ये कृते अभ्रम् इति रूपं सिद्धं भवति। अग्रे अत्र अन्यामपि काचित् व्युत्पत्तिः अस्ति खलु खलु न भ्रश्यन्ति आपः यस्मात्। भ्रंशु अधः पतने इत्यपि व्युत्पत्तिः उच्यते। अन्येभ्यो दृश्यन्ते इत्यनेन डप् प्रत्यये। तर्हि नञ् भ्रम् ड ड इत्यस्य अ अवशिष्यते। द्वित्वसामर्थ्यादवस्यां क्रियर्लोपः इत्यनेन भ्रम्। भ्रम् इत्यत्र यः टिभागः अम् तस्य लोपः क्रियते। न लोपो न इत्यनेन नकारस्य लोपः भवति। अभ्र अभ्र। एवं व्युत्पत्तिः
जायते नाम यस्मात् आपः न भ्रश्यन्ति नाम अधः न पतन्ति इति नाम तर्हि कः अभिप्रायः नाम अपः नाम जलम् अथवा जलानि उत्थाप्य समुद्रतः उत्थाप्य तत्र तत्र निश्चिते स्थाने एव एते जलानि पातयन्ति के मेघाः यत्र कुत्रापि न पतन्ति इति इति भावः वस्तुतः जलं तु तेभ्यः पतति परन्तु सर्वत्र न पतति यत्र निश्चितं निश्चितेः निश्चिता प्रकृतेः व्यवस्था अस्ति तत्रैव गत्वा आपः तेभ्यः पतन्ति इति भावः एवं समन्वयनं करणीयम् मेदिनीकोशे किमुक्तम् पातयति इति न भवति वा महोदय? आ? किमिति पातयति इति पातयति स्वयं। इति वा हा, अप पातयति खलु? हम्म, अपः अपः आ, पातयति। तथापि वक्तुं शक्यते परन्तु अत्र तु अभ्रशब्ददृष्ट्या व्युत्पत्तिः विचार्यते किल न न भ्रश्यन्ति न पतन्ति इति स्वयं न पतन्ति इति समन्वयनं करणीयं वा इति वा समन्वयनं करणीयं यतः मेघः तु वस्तुतः जडपदार्थः मेघः यदि स्वयं न पतति खलु? हा मेघः स्वयं न पतति जलं पातयति इति सत्यं परन्तु जलं पातयति इति प्रयोगः अपि वस्तुतः लाक्षणिकः यतोहि सा प्रक्रिया सा सृष्टेः एका प्रक्रिया अस्ति वैज्ञानिकाः अत्र जानीयुः अधिकं तु मम मते किम् अस्ति नाम मेघः जडपदार्थः अस्ति सः स्वयं जलस्य पातं कथं वा कर्तुं शक्नोति जलस्य पातं मेघः कर्तुं न शक्नोति परन्तु प्रकृतेः नियमवशात् प्रकृतेः व्यवस्थावशात् तदेवम् अनुभूयते यत् जलं मेघः पातयन् अस्ति एवं खलु एतत् तथैव यथा पृथ्वी अपि जडपदार्थः एव वस्तुतः पृथ्वी गोलः एव अस्ति यत्र वयं स्मः सः जडपदार्थः तथापि पृथ्वी भ्रमति स्वयं भ्रमति तं तां कश्चन अन्यः भ्रामयति सूर्यस्य शक्तिविशेषः सूर्यं तर्हि कः तत्र स्थापयति तर्हि अन्ततः तत्र काचित् चेतना ईश्वरीयचेतना स्वीकरणीया भवति परम उपादानकारणरूपा या अस्याः सृष्टेः निर्मात्री अस्ति अस्तु पातयति इति लाक्षणिकः प्रयोगः स्वीकृतश्चेदपि अस्तु मेघः जलं पातयति इति तर्हि अपि अभ्रशब्दस्य व्युत्पत्तौ तु अत्र निजन्तस्य पातस्य वा प्रसङ्गः नास्ति अत्र किमस्ति न भ्रश्यन्ति नाम न पतन्ति अधः न पतन्ति आपः नाम जलानि यस्मात् सः मेघः भवति इति उच्यते तर्हि वस्तुतः तु मेघात् जलं पतति एव खलु कथमुच्यते न पतन्ति इति तर्हि तत्र एवं समन्वयनं करणीयं नाम मेघाः जलम् उत्थाप्य बहु दूरं दूरं गत्वा तत्र जलवर्षणं कुर्वन्ति मध्ये यत्र कुत्रापि जलस्य पातः तत्र न भवति यतः इदानीं यथा मान्सून् आगच्छति तर्हि एवं वदन्ति खलु समुद्रात् जलं मेघरूपं प्राप्य ततः उत्थाय पुनः पर्वतेषु अथवा तत्र तत्र भूमौ जलं जलवर्षणं जायते इति
अतः तादृशी विवक्षा अत्र स्यात् इति अहं चिन्तयामि। अन्यविधरीत्यापि समन्वयनानि कर्तुं शक्यन्ते इति मया किञ्चित् अत्र कृतम्। एषा अपि व्युत्पत्तिः उक्ता, अतः अन्यथा एतदपि अस्ति खलु, अभ्रगतौ गतिं करोति यः सः मेघः, आकाशे गतिं करोति यः सः मेघः इत्यपि अस्ति एव अपरापि व्युत्पत्तिः। अपो बिभर्ति, जलानाम् अथवा जलस्य धारणं करोति, भरणं करोति इति अपि व्युत्पत्तिः पूर्वमुक्ता एव। सम्यक्। आं महोदय। मेघः द्वितीयः शब्दः अस्ति। मेघविषये किं कथयति? मेहति, मिह सेचने नाम सेचनं करोति सर्वत्र, अस्मात् अच् प्रत्ययः भवति। न्यङ्क्वादित्वात् कुत्वं नाम अत्र एतेन सूत्रेण कुत्वं भवति, हकारस्य स्थाने घकारः भवति। मेघ लघुपदगुणश्च भवति, मेघ अ मेघा इति प्रत्यय इति शब्दः सिद्धः भवति, नाम सर्वत्र सेचनं करोति जलेन इति विवक्षा। अत्र मेदिनीकोशस्य पङ्क्तिः अस्ति पुनः। मेघः मेघो मुस्ताजलदयोः मेघो मुस्ताजलदयोः मुस्त मुस्ताजलदयोः किमस्ति मुस्त किमस्ति एतत् दीर्घो अङ्गकोशे पठितं तथा मुस्तः इति शब्दः अस्ति, अर्थः हारावली एकशिखायामस्य बहुमूलसम्बद्धतया यथा तथा त्वम् इति अर्थाः अन्येऽपि सन्ति मुस्तशब्दस्य अन्यस्मिन् कोशे द्रष्टव्याः। आम्, मुस्ताजलदयोः पुमान्, एवं पर्यायशब्दाः अपि मुस्तार्थे अपि च जलदार्थे, जलदः स एव मेघः एव। मुस्तशब्दस्य इतोपि कोशान्तरेषु अन्यपर्यायशब्दाः द्रष्टव्ये। अस्तु, अग्रिमः शब्दः भवति तत्र वारिवाहः, वारि वहति। तर्हि वारि उपपदे कर्मण्यधिकरणे च नैव कर्मण्यण् इत्यनेन अण् प्रत्ययः, वारि वह अण्, उपधा वृद्धिः अतोपधाय वारिवाह वारिवाह विभक्तिकार्ये कृते वारिवाहः इति रूपं सिद्धं भवति। सम्यक्। स्तनयित्नुः अग्रिमः शब्दः स्तनयति। तर्हि स्तनगदी देवशब्दे, स्तनधातुः गदधातुः च देवशब्दार्थे भवति। चुरादौ एषः अदन्तः अस्ति। तनि हृषि इत्यादिना इत्नुच् प्रत्ययः भवति अनादिसूत्रेण। इत्नुच् इत्यस्य इत्नु अवशिष्यते, चकारस्य संज्ञा भवति। का स्थितिः जाता? तन् णिच् इत्नु, णिचः इ अवशिष्यते, स्तनि इत्नु। स्तनि इत्नु इत्यवस्थायाम् अयामन्ताल्वाय् यत्न विष्णुषु इति एकं सूत्रं वर्तते अष्टाध्याय्यं। तेन सूत्रेण स्तनि इत्यत्र इकारस्य नाम णि इत्यस्य यः इकारः अस्ति तस्य अयादेशः भवति, णिरणिट् इत्यस्य अपवादः एषः भवति। अतः स्तनय इत्नु, स्तनयित्नु विभक्तिकार्ये कृते स्तनयित्नुः नाम शब्दं करोति। स्तनशब्दे इति अस्ति खलु धातुः, शब्दं करोति गर्जनादिना, सः स्तनयित्नुः मेघः भवति इति भावः। हम्म, हम्म। वारिवाहः तत् स्तनयितुः बलाहकः। अग्रे अन्यदपि किमुच्य कथयन्नस्ति एकत्र वारिवाहकः प्रचोदरादिः। हम्म, हम्म। वस्तुतः महोदय क्षम्यतां महोदय, महोदय स्तने योग इत्नु इति स्थितो महोदय स्तनि इति गुणं न प्राप्नोति, आर्धधातु प्रत्यय अस्ति इत्नु। अतएव
अनिडादौ आर्धधातुके अनिडादौ आर्धधातुके प्रत्यये णेर् लोपः भवति प्राप्नोति केन णेर्णिति इति गुणमपि प्रबाध्य अस्तु सः लोपः अपि न भवेत् अतः तं लोपमपि प्रबाध्य एषः अयादेशः साक्षात् उच्यते इकारस्य अयामान्ताल्वा येन विष्णुषु अतः स्तने इत्नु इति स्थिते ततः अयादेशे स्तन इत्नु न न क्षन्तव्यम् अयादेशः साक्षादेव कृतः अस्ति इकारस्य णेः स्तनय इत्नु स्तनयित्नु तावदेव एवं बाध्यबाधकभावः सूत्रेषु अस्ति सम्यक् अस्तु महोदय देव शब्दे अपि च शब्दे इति शब्दद्वयोः मध्ये को भेदः देव शब्दे अपि च शब्दे अत्र महोदय धातु देवशब्द देवशब्दे देवानां शब्दः देवशब्दः इति स्यात् इतोपि एकवारम् एतद् धातुपाठेऽपि द्रष्टुं शक्नुमः तत्र स्तनधातु चौरादिकः एकवारं पश्यामः स्तनः शादिः अपि अस्ति एकः साक्षात् केवलः शब्दार्थकः भौवादिकः चुरादिषु तु देवशब्दार्थकः अस्ति नाम तदेव मेघः अपि देवः अस्ति खलु एकः अतः तस्य शब्दे इति चिन्तनीयमत्र देवस्य शब्दः देवशब्दः चुरादिषु तेन इति महोदय यदि वयम् आङ्ग्लभाषायाम् अर्थ पश्यामः तत्र अ, अर्थ मध्ये भेदः अस्ति शब्द इत्युक्ते साउंड देव शब्द इत्युक्ते थंडर स्टॉर्म इति उच्यते to have thunderstorm to have cloud colosine कोलिजन collision किमपि स्यात् तर्हि आम् आङ्ग्लभाषया तु सामान्यतया उक्तः परन्तु हिन्द्यामपि तावदेव एतेन उक्तं मेघगर्जना अतः एव वदामि देवशब्देन कदाचित् एतेन एतेन व्याख्यात्रा मेघः एव देवत्वेन स्वीक्रियमाणः अस्ति इति भावः तस्य शब्दः तावदेव दिवुक्रीडा विजिगीषा इत्यादिषु इत्यादयः बहवः अर्थाः भवन्ति खलु दिवशब्दस्य दिवधातोः येन देवशब्दः निष्पन्नः अतः एवं समन्वयं कर्तुं शक्यते महोदय अस्तु वारिवाहकः इति मध्ये किमर्थं कथयन्नस्ति एषः प्रश्नः यद्यपि स्तनयत्नुः यदनन्तरमस्ति बलाहकः इति मध्ये वारिवाहकः इति पुनः किमर्थं वदन्नस्ति व्याख्याता रोदरादिः किमर्थम् एतत् मध्ये आनीय एतस्य पठनस्य प्रयोजनं किं द्रष्टव्यं पश्यामः सद्यः अग्रिमं शब्दं पश्यामः अग्रिमः शब्दः कः अस्ति बलाहकः बलाहकः इति अस्ति शब्दः तर्हि तत्र कथयति बलाकाभिर्हायते गम्यते इति बलाहकः अस्ति तर्हि बलाका इति शब्दस्य कोऽर्थः बलाकः बलाकाभिः हायते गम्यते अस्तु एकवारं रूपसिद्धिं कुर्मः ओहान्ते गतौ नाम बलाका इति उपपदे हा धातुः अस्ति ओहान् ओकारस्य इति संज्ञा णकारस्य च इति संज्ञा कर्मणि कुन् औणादिकः कुन् प्रत्ययः भवति तस्य वु इति अवशिष्यते तर्हि बलाका हा बलाका हा कुन् कुन् इत्यस्य अवशिष्यते बला कुन् इत्यस्य वु इति अवशिष्यते योर्नाको इत्यनेन अकादेश बलाका हा अक हा इत्यस्य आकारस्य लोपः बलाका हक
बलाका हक, तर्हि अत्र कथयति पृषोदरादिः, नाम पृषोदरादित्वात् एषः शब्दः साधुः मन्यः। नाम बलाका इत्यत्र का इत्यस्य लोपः पृषोदरादित्वादेव चिन्तनीयः। तर्हि बलाहक, हक तु अधुना साधितमेव, मेलनेन बलाहक इति रूपं साधनीयम् इति एकः प्रकारः व्युत्पत्तेः। बलेन हीयते आहायते वा, बल उपपदे सति आङ् उपसर्गपूर्वक हा धातोः किं खलु कुन् इति प्रत्ययः, पुनः तदेव उ अकादेशः। तर्हि बल आ हा अक अन्य व्युत्पत्ति पूर्वदेव आङ् उपसर्गः अत्र योजितः अस्ति, बलाः बलाहक एवमपि सिद्धिः भवितुमर्हति एवं खलु। हा इत्यत्रापि हीयते इत्यत्रापि हा धातुः भवति खलु, तस्य कर्मणि प्रयोगः एषः हीयते, एवं न वा? पश्यन्तु, हीयते, हा पश्यन्तु, धातुद्वयमस्ति, ओहाक् त्यागे इत्यस्य भावकर्मणः अपि भवति, पुनः हि गतौ इति यः धातुः अस्ति सः अपि धातुः अस्ति, एवं खलु। तस्यापि भावकर्मणः एव हीयते इति भवति। अतः यं कमपि धातुं स्वीकृत्य अत्र, परन्तु हि इति धातुः तु प्रायः न स्वीकर्तुं शक्यते, तत्र इकारः अस्ति खलु, अतः हा इत्येव धातुः हीयते इत्यत्रापि स्वीकरणीयः इति चिन्तयामि। धातोः अर्थम् आदाय समन्वयनम् अर्थस्य करणीयम्। आम्, बलाका शब्दः कस्मिन् अर्थे प्रयुक्तः पश्यन्तु किञ्चित्, पश्यामः। बगुला महोदय, बगुला। बगुल्ला, बगुला बगुला बकः, बक, बकः, आम् आम्। बक तस्मिन् अर्थे अ, एवं प्रयुज्यते। तर्हि एवं द्विधा अत्र व्युत्पत्तिः उक्ता वर्तते। महोदय, अत्र बलाक् अभिहार्यते इति को अर्थः? अभिहार्यते प्रथमं व्युत्पत्ति। बलाकाभिः, आम्, बलाक् बलाकाभिः, हार्यते, गम्यते। अभिहार्यते इत्युक्ते गम्यते। बलाकाभिर्हायते इति मया उक्तं खलु, न न तथा नास्ति, अभिर्हायते, बलाक् बलाकाभिः हायते, हार्यते नास्ति, बलाकाभिः हायते, गम्यते इत्यर्थः, उक्तं खलु, महान् गतौ तस्य पर्यायशब्दः अपि उक्तः अस्ति, गम्यते इति। बलाकाभि इत्युक्ते महोदय अत्र कर्तृवाचकम् अस्ति, बलाकाभि गम्यते। आम्, नाम बगुलों के द्वारा जाया जाता है जो, अथवा जिसके पास जाया जाता है, डयनं कृत्वा तस्य सविधेव प्राप्नुवन्ति मेघस्य सविधे, अतः हम्म, बलाहकः अस्ति एषः इति हम्म, अभिप्रायः। हम्म। अस्तु। अग्रे, अत्र महोदय द्वितीय लौकिक विग्रहापि महोदय बलेन हीयते आयते। अत्र को अर्थः महोदय बलेन हीयते? तत्रापि हा धातुः गत्यर्थकः स्वीकृतः खलु, बलेन हाँ, आहायते अथवा हीयते, नाम तदेव गम्यते इत्येव अर्थः। तर्हि बलेन गमनं तद् द्रष्टव्यं, कथं कस्मिन् प्रसङ्गे उक्तम्, एषा व्युत्पत्तिः कथम् इत्युक्ते अत्र। महोदय वल् वल् इति अत्र कस्मिन् अर्थे प्रयुक्तः? वलेन इति तृतीय एकवचनं। प्रायः एतत् वल्, बलेन स्यात्, हा, पाठभेदं पश्यन् अस्मि, तत्र वकारः नास्ति बकारः अस्ति, बलेन, बल के, उभयोरभेदः। तत्तु अस्ति, परन्तु पाठभेदमपि पश्यन् अस्मि, तत्र बकारः अस्ति पुस्तके, नाम बलपूर्वकं यत् हीयते, नाम गम्यते, ही धातुद्वयं पठितं खलु अस्माभिः, हीयते इत्यत्र धातुद्वयं भवितुमर्हति इति पठितं खलु, एकः तु ओहाङ् हा इत्येव धातुः, हा वा ओहाक वा, एकक्षणम्, अत्र पश्यन्, ओहाक त्यागे, ओहाक ओहाक त्यागे। अपरः
गत्यर्थकः वृद्ध्यर्थकश्च, परन्तु सः धातु हा नास्ति, सः धातु हि इति अस्ति। हि इति बलाहकः इत्यत्र स्वीकर्तुं न शक्यते, तत्र इकारः अस्ति। हा इति त्यागार्थकः एव स्वीकरणीयः स्यात् उभयत्रापि। तर्हि एवं यदि व्युत्पत्तिः उच्यते हीयते, तर्हि तत्र हीयते इति कर्मप्रयोगः। हायते, तर्हि हायते इति कीदृशः प्रयोगः? ओ हाक् इत्यस्य हायते इति कर्मणि स्यात् खलु? तर्हि न, तस्य तु हीयते अस्ति। पश्यामः। आ, तद् ओहाङ्गतौ अस्ति, हायते इति स्वीकरणीयम्। हायते इति स्वीकरणीयं चेत् ओहाङ् इति धातु, हीयते इति स्वीकरणीयं चेत् ओहाक् इति धातु। उभय अर्थः तु समानः एव अस्ति खलु गत्यर्थकः। अन्ततः अत्र आगच्छामः चेत् तर्हि बलेन, बलस्य प्रयोगेण गम्यते इत्येव अर्थः आगतः खलु। नाम यस्य सविधे गन्तव्यं चेत् बलमपेक्षितं, तर्हि तद्गमनं कथम् इति तु द्रष्टव्यम्। का विवक्षा अत्र ग्रन्थकारस्य, अथवा एवं रीत्या व्युत्पत्तौ विवक्षा का, पौराणिकप्रसङ्गः द्रष्टव्यः। परन्तु सर्वत्र सर्वदापि प्रकृतिप्रत्ययोः अर्थः बलम् पदार्थ, इति संवरणे इत्यपि अस्ति वा महोदय? बहवः अर्थाः सन्ति। अ, तर्हि संवरणं नाम किम्, तस्यापि अर्थस्य समन्वयनम् अत्र द्रष्टव्यम्। परन्तु तदपि अस्ति, नाम सर्वदापि प्रकृतिप्रत्ययः पदार्थम् अनुसरेत् इत्यपि नास्ति। वलव बलव, वल बल प्राणने इति अस्ति। वल इति स्वीकृतं चेत् तर्हि तु संवरणं तदेव। हा, तथा चेत् न बलेन एतत् संवरणम् इति अर्थः स्वीकृतश्चेत् तर्हि तु बलेन हायते, अत्रापि अर्थसमन्वयनं कथं? बादल को जो बलपूर्वक ढका जाता है, आच्छादित किया जाता है, तत्रापि समन्वयनं कर्तुं कष्टमस्ति खलु, अथवा द्रष्टव्यं कथं। अतः एव एषापि कश्चन पक्षः अस्ति, नाम सर्वत्र प्रकृतिप्रत्ययाः पदार्थे, प्रकृतिप्रत्ययोः यः अर्थः, सः अर्थः पदार्थेन सह अन्वयं भजेत एव इति सर्वदापि न, सर्वदा भवेदेव इति नापि भवति इत्यपि अस्ति। एवं खलु? अतः एवं रीत्या पश्यन्तु। भवतु अग्रे किमस्ति? बलाहकः। अस्तु, तर्हि अद्य एतावदेव पर्याप्तम्। अग्रिमं श्लोकमेव वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठे भवतां कश्चन इतोपि संशयः चेत् वदन्तु। तर्हि महोदय, मेघो मुस्ता जलद्युः हम्म, इत्युक्ते जलद इति एकः अर्थः, मुस्ता इति अपि आम्, अन्यः अर्थः। मुस्ता तथैव इति महोदय कश्चन तृणविशेष अस्ति। स्यात्, कोशः द्रष्टव्यः, दृष्टः भवता? हा, आम् महोदय, सम्यक् दृष्टः। तत्र सम्यक्। महोदय, हा, तत्र मुस्ता इति स्त्रीलिङ्गे भवितुमर्हति, जलति एवम् इति। एवम् हा। एवम् एवम्, अतः एव आ इति समन्वयम्। अन्यथा मुस्त प्लस अजलद इति तु कर्तुं न शक्नुमः। तो अत्र महोदय अन्ते लिखितं मुस्ता जलदयोः पुमान्। हाँ, पुल्लिङ्गे भवति। नाम तो मुस्तार्थे, मुस्तार्थे जलदार्थे च मेघशब्दः पुल्लिङ्गे भवति। मुस्ता अस्तु शब्दः तु स्त्रीलिङ्ग एव। अस्तु अस्तु, इत्युक्ते मुस्ता इत्यर्थे मेघ शब्दः पुल्लिङ्गे। पुल्लिङ्गे भवति इति अस्तु भाति। अस्तु, अवगतं महोदय, अस्तु अवगतम्। अवगतं खलु? अस्तु, आम्। इदमस्ति विषयः। तर्हि भवतु, इतः अग्रे पठिष्यामः। मङ्गलं कुर्मः।
यस्य ज्ञानदया सिन्धोरगाधस्यानघागुं सेव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च अस्माकं क्रमे दिग्वर्गस्य पञ्चमः पाठः एषः प्रवृत्तः। अग्रिमे पाठे अग्रिमं विषयमादाय सम्बद्धमेव पद्यमादाय पुनः चिन्तनं करिष्यामः। नमो नमः। धन्यवाद महोदय। शुभदिनं। धन्यवादः महोदय, शुभदिनम्। धन्यवादः।